श्री गणेशाय नमः पंचमुखी हनुमान कवच सर्व प्रकार के अनिष्ट दूर करने वाला है इसके नियमित पाठ से सभी प्रकार के रोग और कष्ट दूर होते हैं पंचमुखी श्री हनुमान जी का चित्र यदि घर के प्रवेश द्वार पर लगाया जाए तो बड़ा ही मंगल कार्य होता है और श्री हनुमान जी की कृपा प्राप्त हो जाती है भक्तजनों आइए पंचमुखी श्री हनुमान जी की कवच का पाठ करते हैं श्री गरुड़ उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरि यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं कुर्वन्तु वानरं वक्त्रं कोटिसूर्यः समप्रभं दंष्टाकरालवदनं रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रते जो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रम् वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिक्रिन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पाताल सिंहवेताल ज्वररोगादिकृन्तनम् हयाननं घोरं दानवान् तत् परम् येन वक्त्रेण विप्रेन्द्र तारकाख्यं महासुरं जघान् शरणं सर्वशत्रुहरं परं ज्ञात्वा पञ्चमुखं रुद्रम् हनुमन्तं दयानिधम् त्रिशूलं पाशमं आशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् हिन्दिपालं ज्ञानमुद्रां दशभिर्मुनि पुङ्गवम् धारयन्तं भजाम्यहम् प्रेतासनोपविष्टम् तं सर्वाभरणभूषितम् दिव्यमाल्याम्बरधर दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवं हनुमद्विश्वतोमुखम् पञ्चास्यमच्युतमनेकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटैरूपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशम् मनसा स्मरामि कटेशं महोत्साहं सर्वशत्रुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापदमुद्धर ॐ हरिमर्कटमर्कटमन्त्रमिदं परिलिख्य ति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलम् यदि मुञ्चति मुञ्चति वामलता इदं कवचं पठित्वा तु महाकवचं नरः एकवारं जपेत् स्तोत्रं सर्वशत्रु द्विवारं तु पठेन् नित्यम् पठिन् नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठिन् नित्यं सर्वरोगनिवारणम् पञ्चवारं पठिन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करं सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यम् अष्टकामार्थसिद्धिदं नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेदध्रुवं निर्बलोरोगयुक्तञ्च महाव्याधादिपीडितः कवचस्मरणेनैव महाबलं वाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम् श्रीहनुमतये नमः